इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। भारतस्य वस्तुसेवयोः समग्र निर्याते 5.5% वृद्धिः पञ्जीकृतास्ति। वित्तवर्षेऽस्मिन् निर्यातः अत्युत्तमरीत्या $61.8 बिलियन मितः सञ्जातः अस्ति। अमेरिकायां ट्रम्प प्रशासनेन चीनदेशात् आयातितेषु वस्तुषु 45.2% मितस्य नवीन आयातशुल्कः संस्थापितः अस्ति। प्रवर्तन निदेशालयः रॉबर्ट वाड्रा इत्यस्मात् निरन्तरं द्वितीयदिवसे अपि हरियाणायां भूमिक्रयणेन सम्पृक्तम् अन्वीक्षणम् अधिकृत्य नवदिल्ल्यां परिप्रेक्षां कुर्वन्नस्ति। छत्तीसगढ़स्य बस्तर क्षेत्रे सुरक्षाबलैः सह जाते द्वन्द्वे द्वौ माओवादिनौ मारितौ। अपि च आईपीएल क्रिकेट द्वन्द्वे अद्य सायं नवदिल्ल्यां दिल्ली कैपिटल्स दलं राजस्थान रॉयल्स दलं सम्मुखीकरिष्यति। स्पर्धा इयं सायं 7:30 भविष्यति। अथ वार्ताः विस्तरेण। भारतस्य वस्तुसेवयोः समग्र निर्याते 5.5% वृद्धिः पञ्जीकृतास्ति। वित्तवर्षेऽस्मिन् निर्यातः अत्युत्तमरीत्या $61.8 बिलियन मितः सञ्जातः। वाणिज्योद्योग मन्त्रालयेन संकलिते विवरणानुसारं यत्र देशस्य समग्र निर्यातः 0.93 बिलियन इति सञ्जातोऽस्ति, तत्रैव आयातः 1.19 बिलियन मिति सञ्जातोऽस्ति। विवरणानुसारम् अस्य वर्षस्य मार्च मासे भारतस्य वाणिज्यिक हानि संवर्ध्य $0.54 बिलियन इति सञ्जातास्ति। अस्मिन् मासावधौ व्यापारिक निर्यातः 0.7% संवर्ध्य $1.47 बिलियन मिति समाजायत। एतन्मध्ये मार्च मासे व्यापारिक आयातः 11.3% वृद्धिं समाप्नोत्। अमेरिकायां ट्रम्प प्रशासनेन चीनदेशात् आयातितेषु वस्तुषु 45.2% मितस्य नवीन आयातशुल्कः संस्थापितः अस्ति। अनेन द्वयोः देशयोर्मध्ये आयातशुल्कस्य द्वन्द्वः प्रावर्तत। यह रात्रौ व्हाइट हाउस इत्यनेन प्रकाशिते एकस्मिन् तथ्यपत्रके एषः विस्तृतनिर्णयः स्वीकृतः अस्ति। बीजिंग इत्यस्य वार्तमानिक निर्यात प्रतिबन्धान् प्रत्युत्तरशुल्कान् च विरुध्य उत्तररूपेण अयं निर्णयः समागतः अस्ति। व्हाइट हाउस इत्यनेन एकस्मिन् वक्तव्ये सबलं प्रोक्तं यत् अयं पदक्षेपः राष्ट्रपतिनः डोनाल्ड ट्रम्पस्य प्रवर्तमानस्य अमेरिका फर्स्ट ट्रेड पॉलिसी इत्यस्य भागरूपेण अस्ति। प्रशासनेन सैन्य एरोस्पेस सेमीकण्डक्टर उद्योगेभ्यः गैलियम जर्मेनियम एंटीमनी चेत्यादि महत्वपूर्ण तत्त्वैः सह महत्वपूर्ण उच्च प्रविधि सामग्रीषु प्रख्यापितं प्रतिबन्धं विरुध्य चीनस्य उपरि आरोपः प्रख्यापितः अस्ति। विदेश मन्त्रालयस्य प्रवक्ता लिन जियान इत्यनेन व्हाइट हाउस इत्यस्य वक्तव्यं विरुध्य उत्तरं प्रदत्तं यत् चीनः अधुना संयुक्त राज्य अमेरिकायाम् आयातितेषु वस्तुषु 45.2% मितम् आयातशुल्कं सम्मुखीकरोति। प्रवर्तन निदेशालयः कांग्रेस दलस्य वरिष्ठ नेत्री प्रियंका गांधी वाड्रा इत्यस्याः पतिना रॉबर्ट वाड्रा इत्यनेन निरन्तरं द्वितीयदिवसे अपि परिप्रेक्षां कुर्वन्नस्ति। हरियाणायां भूमिक्रयणेन सम्पृक्तम् अन्वीक्षणम् अधिकृत्य नवदिल्ल्यां प्रवर्तन निदेशालयस्य कार्यालये तेन इयं परिपृच्छा प्रचलति। एतत् प्रकरणं वाड्रायाः संस्थानेन गुरुग्रामनगरे भूमिक्रयणसम्बद्धम् अस्ति। इतः पूर्वं यः अपि प्रवर्तन निदेशालयेन रॉबर्ट वाड्रायाः परिपृच्छा कृता आसीत्। छत्तीसगढ़स्य बस्तर क्षेत्रे सुरक्षाबलैः सह जाते द्वन्द्वे द्वौ माओवादिनौ मारितौ। द्वयोर्विरुध्य 13 लक्षरूप्यकाणां सामूहिक पुरस्कार राशिः आसीत्। बस्तर जनपदस्य पुलिस महानिरीक्षक सुंदर राज पी इत्येषा अकथयत् यत् कोण्डागांव नारायणपुर जनपदयोः सीम्नः सम्पृक्तानां किलम बरगम ग्रामाणां वनेषु ह्यः सायं द्वन्द्वः सञ्जातः। तदा जनपदारक्षिबलानां
एकं दलं नक्सल विरुद्धाभियानं समारभत। जिला कोंडागांव नारायणपुरी बस्तर के सीमावर्ती कीलम बुर्गम जंगल क्षेत्र में प्रतिबंधित एवं गैर कानूनी सीपी महोदय संगठन के पूर्वी बस्तर डिविजनल कमेटी कैडर्स को उपस्थिति की। आज सुरक्षा का आधार पर डीआरजी कोंडागांव टीम दिनांक 15 अप्रैल को सर्च अभियान के लिए रवाना हुई थी। अभियान के दौरान 15 अप्रैल को शाम से लेकर अनेक बार माओवादी एवं सुरक्षा बल के बीच में मुठभेड़ हुई। मुठभेड़ के उपरांत इलाका का सर्चिंग में 2 माओवादियों का डेड बॉडी रिकवर किए गए थे। दोनों माओवादियों का शिनाख्ती डिविजनल कमेटी मेंबर हल्दर एवं एरिया कमेटी मेंबर रामे के रूप में हुआ। हल्दर के ऊपर 8 लाख इनाम एवं रामे के ऊपर 5 लाख इनाम पूर्व से घोषित है। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रिय महिला योगः NCW इत्यनेन पश्चिम बंगालस्य मुर्शिदाबाद जनपदे जातायाः हिंसायाः अन्वीक्षणाय एका समितिः निर्मिता अस्ति। आयोगस्य अध्यक्षतायां विजया रायटकरस्य नेतृत्वे 4 सदस्यानां समितिः मुर्शिदाबादे हिंस्रप्रभावितानां क्षेत्राणां यात्रां विधास्यति। सहैव स्थानीय पीडितानां परिवारेण सह वार्तां विधास्यति। अवधेयं यत् आयोगेन मुर्शिदाबाद जनपदस्य मंदिरपारा क्षेत्रे सांप्रदायिक अशान्ति समये महिलाभिः सह जातस्य दुराचरणस्य सूचनानां स्वतः संज्ञानं गृहीतम् आसीत्। मध्यप्रदेश सर्वकारेण स्पष्टीकृतमस्ति यत् लाडली बहन योजना इत्येषा पूर्ववत् प्रचलिष्यति। राज्य सर्वकारेण अधुना अस्याः योजनायाः अन्तर्गतं प्रतिमासं दीयमानाय राशये एका समयसीमा अपि निर्धारिता अस्ति। राज्यस्य नगर विकास आवास मंत्री कैलाश विजयवर्गीयः प्रोक्तवान् यत् अधुना अयं राशिः लाडली बहन योजनायाः लाभार्थिभ्यः बैंक माध्यमेन प्रत्येकं मासस्य 10 दिनाङ्कतः 15 दिनाङ्कं यावत् प्रेषयिष्यते। मुख्यमंत्री डॉक्टर मोहन यादवः अपि स्पष्टम् अकरोत् यत् सर्वकारः कामपि जनकल्याणकारी योजनां नैव अवरोधयिष्यति। 1250 की राशि डालते हुए हमने जो कमिटमेंट किया है कि बहनों की जिंदगी में लाडली बहनों की राशि लगातार डालते रहेंगे और एक तरह से हर महीने रक्षाबंधन मनाएंगे। मैं आज आपके सामने इस बात को पुनः दोहराना चाहूंगा कि बहनों की बेहतरी के लिए हमने बहुत सारे प्रकार से योजना बनाई है। गरीब महिला, युवा, किसान और बहनों के लिए जिस प्रकार से सरकार काम कर रही, ये हम उनके लिए न केवल अपनी प्रतिबद्धता दिखा रहे हैं बल्कि बहनों की जिंदगी में बेहतर से बेहतर करने का प्रयास कर रहे हैं। अस्याः योजनायाः अन्तर्गतं लाभार्थिने 50,200,000 रूप्यकाणि प्रदास्यन्ते। रेलमन्त्री अश्विनी वैष्णवः अद्य भारतीय रेलयानस्य 270,100तम्यां वर्षपूर्त्यावसरे भारतस्य प्रथमां रेलयात्रां स्मारितवान्। ऐतिहासिकं क्षणं स्मारयता सः प्रोक्तवान् यत् भारते प्रथमा रेलयात्रा 53-तमवर्षस्य अप्रैल मासस्य 16 दिनाङ्के महाराष्ट्रतः ठाणे क्षेत्रं यावत् समारब्धा आसीत्। सः प्रोक्तवान् यत् अयं दिवसः जनेभ्यः सार्वजनिक अवकाशत्वेन घोषितः आसीत्। भारतं ब्राजील देशं च समेत्य अन्यैः G4 राष्ट्रैः संयुक्तराष्ट्र सुरक्षा परिषदे धर्माधारितासनानाम् आवण्टन प्रस्तावनस्य विरोधं कृतमस्ति। संयुक्तराष्ट्रसंघे भारतस्य स्थायी प्रतिनिधि पार्वथनी हरीशः अवदत् यत् परिष्कारार्थं धार्मिक सम्बद्धतादीनाम् एतादृशानां नूतन मापदण्डानां परिचयस्य प्रस्तावाः संयुक्तराष्ट्रसंघस्य पूर्वस्थापितानां प्रथानां विरुद्धाः सन्ति। भारतस्य मुख्य न्यायाधीशः संजीव खन्ना इत्यसौ BR गवई इत्यस्य नाम्नः प्रस्तवनं नवन्यायाधीशरूपेण कृतवान्। श्रीगवईवर्यः सर्वोच्च न्यायालयस्य द्वितीयः वरिष्ठतमः न्यायाधीशः अस्ति। तस्य नाम्नः प्रस्तवनं केन्द्रीय विधि मन्त्रालयम् अकरोत्। ध्यानास्पदं वर्तते यत् वर्तमानस्य मुख्य न्यायाधीशस्य संजीव खन्ना वर्यस्य कार्यकाल मई मासस्य 13 दिनाङ्के पूर्णतां यास्यति। IPL इति क्रीडाद्वन्द्वे अद्य सायं नवदिल्ल्यां दिल्ली कैपिटल्स् दलं राजस्थान रॉयल्स् दलं सम्मुखीकरिष्यति। स्पर्धा इयं सायं 7:30 भविष्यति। इयम् इति